च मे सोषा सोषा मे च मे सोषा मे सोषा सोषा मे सोषा च सोषा मे सोषा च सोषा च सोषा सोषा च मे च सोषा सोषा च मे सोषेति सोषा च मे च मे सुदिनको सुदिनं मे च मे सुदिनम् मे सुदिनको सुदिनं मे सुदिनं च सुदिनं मे सुदिनं च सुदिनं च सुदिनको सुदिनं च मे च सुदिनको सुदिनं च मे सुदिनमिति सुदिनं च मे च मे मयिति मे अपायो द्रवणे रसः तमहमस्मामुष्याजनाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपायोर्मौ रसः तमहमस्मामुष्याजनाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्याजनाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्याजनाय आयुषे दीर्घायुत्वाय गृह्णामि वृषशैलाधिपये वदैवतन्नः वृषभात्रेश्वरये वदैवतन्नः फणिशैलाधिपये वदैवतन्नः भगवान् वेङ्कटये वदैवतन्नः श्रे श्रीनिवासः परदैवतन्नः श्री श्रीनिवासः परमन्धनन्नः श्री श्रीनिवासः कुलदैवतन्नः श्री श्रीनिवासः परमागतिर्नः वक्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयितो विजयताम् सर्वदाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमाविधा शोभमानम् महीयते धान्यम् धनम् पशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामी पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय ईशानां जगतोऽस्य वेङ्कटपदेर्विष्णोः परां प्रेयसे तत्वक्षस्थलनित्यवासरसिका तत्क्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम् शतमानम् भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति वेङ्कटेश्वर प्रसाद सिद्धिरस्तु सकल कल्याण समृद्धिरस्तु।
Oh